नमस्कार मी अरविंद आठले ह्याला पूर्ण नवरात्र आपण सौंदर्य लहरी या स्तोत्रावर टिप्पणी आणि सांग त्याचं वर्णन आपण सुंदर ऐकत आहात हे आद्य शंकराचार्य यांचं हे स्तोत्र अतिशय प्रसिद्ध आहे आणि महत्वाचं आहे तर हे स्तोत्र डॉक्टर अमरीश खरे यांच्याकडून याविषयी आपण सखोल प्राप्त केलेलं आहे त्याची सर्व विमा आपण त्यांनी केली त्याच्यामध्ये दोन भाग आहेत एक पहिले एकेचाळीस श्लोकांपर्यंत आनंद लहरी आणि नंतरचे पुढचे सगळे श्लोक सौंदर्य लहरी देवीचं वर्णन गुरूंनी केलेलं आहे हे सगळं झाल्यानंतर अनेक लोकांची मागणी होती की ह्याचा ऑडिओ आम्हाला जे सध्या उपलब्ध ऑडिओ आहेत हे सगळे साऊथ इंडियन टाईप त्याचे उच्चार असल्यामुळे आणि मूळ वृत्तात ते नाही आहेत शिखरणी वृत्तामध्ये हे सर्व स्तोत्र आहे त्यामुळे आज तुमच्यासमोर मी ते ऑडिओ शिखरणी वृत्तातलं घेऊन येतो आहे आचार्य संहिता जोशी रांगडे यांनी ते गायलेलं आहे या संहिता जोशी डेक्कन कॉलेजमध्ये असिस्टंट प्रोफेसर आहेत आणि त्या मीमांसा फाउंडेशन ऑफ इंडिक स्टडीज याच्या डायरेक्टर आहेत मुख्यतः त्यांनी पाणीनियन ग्रामरमध्ये आचार्य ही पदवी घेतलेली आहे पी एच डी आणि गेले दहा वर्ष त्या संस्कृत शिकवत आहेत डेक्कन कॉलेज संध्याडेक्कन कॉलेजला त्यांच्या तोंडून अत्यंत शुद्ध अशा उच्चारातल हे सौंदर्य लहरी आपण ऐकणार आहात त्याचा लाभ घ्या नमस्कार नमस्कार सर्वप्रथम माझ्याकडून आपल्या सगळ्यांना विजयादशमीच्या मनःपूर्वक शुभेच्छा श्रुतिस्मृती पुराणानां आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकर श्रीमत शंकराचार्यांनी रचलेलं आणि नावाप्रमाणेच अतिशय सुंदर असं सौंदर्य लहरी हे स्तोत्र आदिशक्तीच्या उपासनेमध्ये आणि तंत्रशास्त्रामध्ये या स्तोत्राला अनन्यसाधारण असं महत्व आहे शतश्लोकी म्हणून प्रसिद्ध असलेल्या या स्तोत्राचं वैशिष्ट्य असं की पहिले एक ते एक्केचाळीस श्लोक हे आनंद लहरी या नावाने प्रसिद्ध आहेत तर उरलेल्या भागाला उरलेल्या श्लोकांना सौंदर्य लहरी असं म्हणतात शिखरिणी या वृत्तामध्ये या स्तोत्राची रचना केली असून अतिशय गेय आणि नादमाधुर्याने युक्त असं हे स्तोत्र आहे या नवरात्रामध्ये आणि विशेष करून विजयादशमीच्या मुहूर्तावर हे स्तोत्र पठण करण्याची याचं गान करण्याची एक अपूर्व अशी संधी उपलब्ध करून दिल्याबद्दल मी अरविंद आठले काकांचे मनापासून आभार मानते आणि सर्व गुरुजनांना वंदन करून आपण या भागामध्ये आनंद लहरी याचे पठन करणार आहोत शिवशक्त्यायुक्तो शक्त्या युक्तो यदि भवति शक्त प्रभवितुं न चे देवन्देवो नखलु कुशल स्पंदितुमपि अतस्त्वाmaraध्यां हरिहरविरिंचादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयांसम् पांसुन्तव चरणपङ्केरुहभवं विरिञ्चिस्सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुद्यैनं भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्म जलधौ निमग्नानान्दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वान्नत्वा रतिनयनलेह्ये नवपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां धनुः पुष्पं मौर्वीं मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायोधनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात् लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं सृणमपि दधानाकरतलैः नः पुरमथितुराहो पुरुषिका सुधासिन्धोर्मध्ये सुरविटपि सुरविटपिबाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयान् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम् मूलाधारे कमपि मणिपुरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसिपत्या पत्या विहरसे सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ती पुनरपि रसाम् नायमः अवाप्य स्वां भूमिं भुजगनिभमध्युष्ठवलयम् स्वमात्मानं कृत्वा स्वपिषि कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत्वसुदलकलाश्च त्रिवलयत्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यन्तु हि न गिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीम् नरं वर्षीयांसन्नयनविरसन् नर्मसु जडन् तवा पाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात् त्रुट्यत्काञ्च्यो द्विगलितदुकूलायुवतयः क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषड्त्रिंशन्मनसि चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्ज्योत्स्नाशुद्धां शशियुतजटाजूटमुकुटां वरत्रासत्राणस्फटिकघटिका पुस्तककराम् सकृन्नत्वा नत्वा, नत्वा कथमिव सन्निदधते मधुक्षीरद्राक्षा मधुरी मधुरिमधुरीणाः भणितयः कवीन्द्राणै चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचाम् शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकरता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वा मूर्वीं स्मरति यः भवन्त्यस्यत्र स्यद्वनहरिणशालीनयनाः सहोर्वश्यावश्याः कति कतिरगीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हराधन्ध्यायेद्यो हरमहिषिते मन्मथकलाम् स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रविन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरम्बामृतरसं हृदित्वा माधत्ते यः स सर्पाणान्दर्पम् शपयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीन् निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा न्तः पश्यन्तो दधति परमाह्लादरी भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीम् मुकुन्द त्वयारुत्वावामं त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभू यदेतत्त्वद्रूपं सकलमरुणाभन्त्रिनयनम् उचाभ्यामानम्रं जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वेतत् स्वमपि वपुरीश स्थिरयति सदा पूर्वस्सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत्पूजा पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तं समुकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं नाशङ्की नाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री वितति विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरणी। जरामृत्युहरणी विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यत्क्ष्वेलं कबलितवतः का कालकलना दशम्भोस्तन्मूलन्तव जननिताटङ्कमहिमा का किरीटं वैरिञ्चं परिहरपुरः कैटभिध कठोरे कोटीरे स्खलसि जहिजं भारिमुकुटं प्रणम्रेश्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत् स्थाने तव परिजनोक्तिर्विजयते शेव्ये नित्ये अहमिति सदा भावयति यः किमाश्चर्यन्तस्य त्रिनयनसमृद्धिं तृणयतु महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धाद् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामः क्षितिरथरविशीतकिरणः स्मरोऽहंसश्चक्रस्तदनु च परमार्हरयः अमीहिल्लेखाभिर्तिसृभिरवसानेषु घटितां भजन्ते वर्णास्ते तव जननि नामावयवतां स्मर्योनिं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधिमहाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति तवात्मानमनघम् अत शेषशेषीत्ययमुभयसाधारणतया

मापस्त्वं भूमिस्त्वयि परिणतायान्न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्वव चिदानन्दाकारं शिवयुवतिभावेन विभृशे तवाज्ञाचक्रस्थन्तपनशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशिशुची नाम निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः या कान्त्या यान्त्याः शशिकिरणसारूप्यसरणे विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत् संवित् कमलमकरन्दैकरसिकं भजेऽहंसद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणति यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव तटित्वन्तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्ना रत्ना भरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं ऋषे वे वर्षन्तं त्रिभुवनं तवाधारे मूले सहसमययालास्यपदया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेभ्या उदय विधीमुदिश्य दया सनाथाभ्या जज्ञे जनकजननी इथे आनंदलहरी संप्त आणि त्यापुढे सौंदर्यलहरीचा आरंभ होतो